ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्।
दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्।
ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि
तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः
विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः। विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ
दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्।
ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। ॐ दशरथाय नमः विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्।